Your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यम् गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवामभागम् अणौ महासायकचारुचापं नमामि रामौ रघुवंशनाथम् लालदेहलालीलसे अरुधरि लाल लङ्गूर वज्रदेहदानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयं मनघम् निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम्
नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarkandam session from Valmiki. We are doing the 9th Sarga. We haven't completed that Sarga. We have finished first 30 verses and we'll continue straight away from 31st. So want to volunteer, please raise your hands. We'll start first. Okay? Number 31. प्रध्यायतैवा पश्यत् प्रदीपांस्तत्र काञ्चनान् प्रध्यायत इवा पश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् प्रध्यायत इवा पश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् ध्यायतैवा पश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेभ्यभ्यमन्यत अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत. So little tricky over there. Bhir. So three rekhas are back to back. And then Bhushana, that Mahaprana, and Archir Bhi and Bhushana. Both Mahapranas are back to back. And that last quarter, Pradiptetya So quite few conjunctions going back to back. So be careful. Pradiptetyabhyamanyata. So everything will have stress except for te and deep. So pradiptetyabhya. So tya will have a pressure for because bhya is a conjunct. Okay. ततो पश्यत्कुथासीनन्नानावर्णाम्बरस्रजम् ततो पश्यत्कुत्थासीनन्नानावर्णाम्बरस्रजम् सहस्रं वरनारीणां सहस्रं वरनारीणां नानावेशविभूषितम् सहस्रं वरनारीणां नानावेशविभूषितम् ततो पश्यत्कुत्थासीनन्नानावर्णाम्बरस्रजम् सहस्रं वरनारीणां नानावेशविभूषितम् ततो पश्यत्कुथासीनन्नानावर्णाम्बरस्रजम् सहस्रं वरनारीणां नानावेशविभूषितम् परिवृत्तेर्धरात्रे तु पाननिद्रावशङ्गतम् परिवृत्तेर्धरात्रे तु पाननिद्रावशङ्गतम् क्रीडित्वोपरतौ रात्रौ प्रसुप्तम्
क्रीडित्वोपरतौ रात्रौ प्रसुप्तं बलवत्तदा क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा परिवृत्ते धरात्रे तु पाननिद्रावशङ्गतम् क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा क्रीडित्वो D will be a Ditva. Kriditvo, Ditvo. So D will have one ta over there. And Prasupta, Su will have a pressure. Parivritterdhara, Vru will also have a pressure because double ta is there after it. Parivritterdharatre tu pananidravasangatam क्रीडित्वो परतौ रात्रौ प्रसुप्तं बलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषितम् तत्प्रसुप्तं विरुरुचे निशब्दान्तरभूषितम् निःशब्दहंसभ्रमरं यथा पद्मवनं महत् Varshaji, can you repeat the line, please? Yes. Nishabdaham sabhramara dvitva and rakara will become yakara. Anuswara of ra will become yakara. Nishabdaham sabhramarai yatha padmavanam mahat. निःशब्दहंसभ्रमर यथा पद्मवनं महत् तत्प्रसुप्तं विरुरुचे निशब्दान्तरभूषितं निःशब्दहंसभ्रमर यथा पद्मवनं महत् तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषितं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् अपश्यत् पद्मगन्धीनि वदनानि सुयोषितां तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम्. So quite a play of Rasva Dirgha over there. Samvritadantani short. Meelita. Me is Dirgha. Li is short. Ta. Kshi is long. Ani is short. Meelita kshini. So we have to play over there. Marutihi. Ending is short. Apashyat Padma Gandhini. Dhi is long, ni is short. Vadanani, that ni is short. So Yoshita. So a little play of the Rasva Dirgha. We have to build it correctly. प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा पुनः संवृतपत्राणि रात्राविव बभुस्तदा प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः
इमानि मुखपद्मानि नियतं मत्त षट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति वा मन्यत इति वा मन्यत श्रीमानुपपत्या महाकपिः इति वा मन्यत श्रीमानुपपत्या महाकपिः मेने हि गुणस्तस्ता मेने हि गुणतस्तानि समानि सलिलोद्भवैः मेने हि गुणतस्तानि समानि सलिलोद्भवैः इति वा मन्यत श्रीमानुपपत्या महाकपिः मेने हि गुणतस्तानि समानि सलिलोद्भवैः इति वा मन्यत श्रीमानुपपत्या महाकपिः मेने हि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदीव प्रसन्नाद्यौस्ताराभिरभिशोभिता शरदिव प्रसन्नाद्यौस्ताराभिरभिशोभिता सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदिव प्रसन्नाद्यौस्ताराभिरभिशोभिता शरदीव. So the give a time. I'll repeat that. Yes, second line. शरदिव प्रसन्नाद्यौस्ताराभिरभिशोभिता सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदीव प्रसन्नाद्यौस्ताराभिरभिशोभिता. Thank you, Lataji. Radha Krishnan ji, next 10 verses. स च ताभिः परिवृतः शुशुभे राक्षसाधिपः सजताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमांस्ताराभिरिव संवृतः यदा ह्युडुपदिः श्रीमांस्ताराभिरिव संवृतः सजताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपदिः श्रीमांस्ताराभिरिव संवृतः ह्युडुपतिः श्रीमत् स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमांस्ताराभिरिव संवृतः याश्च्यवन्तेऽम्बरात् ताराः पुण्यशेषसमावृताः याश्च वन्दे भराताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा याश्च वन्दे भराताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा याश्च वन्तेऽम्बरात् ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्नाम् इति मेने हरिस्वदा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषाम् प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिता प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् ताराणामिव सुव्यक्तं महतीनां शुभार्चिषाम् प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम्
ताराणामिव सुव्यक्तं महतीनां शुभार्चुषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्रक्प्रकीर्णवरभूषणाः स्रक् कीर्णवरभूषणाः व्यावृत्तकचपीनस्रक् प्रकीर्णवरभूषणाः व्यावृत्तकचपीनस्रक् प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रोपहत चेतसः पानव्यायामकालेषु निद्रोपहदचेतसः व्यावृत्तगचबीनस्त्रक् प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रोपहदचेतसः व्यावृत्तकचपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रोपहत चेतसः व्यावृत्ततिलकाः काश्चित्काश्चिदुद्भ्रान्तनूपुराः व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित्परमयोषितः पार्श्वे गलितहाराश्च काश्चित्परमयोषितः व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित्परमयोषितः व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित्परमयोषितः मुक्ताहारवृताश्चान्यः काश्चित्प्रस्रस्तवाससः मुक्ताहारवृदाश्चान्यः काश्चित्प्रस्रस्तवाससः व्याविद्धरशनादामः किशोर्य इव वाहिताः व्याविद्धरशनादामा किशोर्य इव वाहिताः मुक्ताहारवृदाश्चान्याः काश्चित्प्रस्रस्तवाससः व्याविद्धरशनादामा किशोर्य इव वाहिताः मुक्ताहारवृताश्चान्यः काश्चित्प्रस्रस्तवाससः व्याविद्धरशनादामः किशोर्य इव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः अगुण्टलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्लालता इव महावने गजेन्द्रमृदिदाः पुल्ला लता इव महावने अगुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिदाः पुल्ला लता इव महावने अकुण्डलधराश्चाम्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्लालता इव महावने चन्द्रांशुकिरणाभाश्च हारः कासांचिदुद्गताः I'll do it again.
चन्द्रांशुकिरणाभाश्च हारः कासांश्चिदुद्गताः चन्द्रांशुकिरणाभाश्च हारः कासांश्चिदुद्गदाः हंसा इव बभूः सुप्तास्तनमध्येषु योषिताम् हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् चन्द्रांशुकिरणाभाश्च हारः हारः कासांश्चिदुद्गदाः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् वेरी गुड चन्द्रांशुकिरणाभाश्च हारः कासांश्चिदुद्गताः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासां च वैदूर्यः कादम्बा इव पक्षिणः अपरासां च वैढूर्यः कादम्बा इव पक्षिणः वैदू दू अल्प प्राण नॉट वैडू वैदू वैढूर्य वैदू दू नॉट द दु हाँ दु अपरासां च वैदूर्यः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हेमसूत्राणि चान्यासां चक्रवागा इवाभवन् अपरासां च वैदूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवागा इवाभवन् अपरासां च वैदूर्यः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवोपेताश्चक्रवाकोपशोभिताः हंसकारण्डवोपेदाश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जघनैः पुलिनैरिव आबगा इव तारेजुर्जगनैः पुलिनैरिव हंसकारण्डवोपेदाश्चक्रवाकोपशोभिताः आबगा इव तारेजुर्जघनैः पुलिनैरिव Thank you, Radhakrishnan ji. हंसकारण्डवोपेताश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जघनैः पुलिनैरिव Lalita ji. Next 10 verses. किङ्किणीजालसङ्काशास्ताहेम विपुलाम्बुजाः किङ्किणीजालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्राहा यशस्तीरा सुप्ता नद्य इवा बभुः भावग्राहाय शस्तीरा सुप्ता नद्यैव बभुः किङ्किणीजालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्राहाय शस्तीरा सुप्ता नद्यैव बभुः Pulambujaha. Let it be full, not jah. No need to cut that because it's a full aki matra. किङ्किणीजालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्राहाय शस्तीरा सुप्ता नद्यैव बभुः Say only hema vipulambujaha. हेम विपुलाम्बुजाः Ha, don't end. Ha, full. हेम विपुलाम्बुजाः So don't cut it. Hema vipulambujaha. हेम विपुलाम्बुजाः Ha, ha. हेम विपुलाम्बुजाः
So you are ending ha. So I'm saying ha. खेम विपुलाम्बुजाः Ha. You have to end with ha, like a ki matra and not cut it off. Okay. किङ्किणी जालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्राहा यशस्तीरा सुप्ता नद्यैवा बभुः मृदुष्वङ्गेषु मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः मृदुष्वङ्गेषु कासांश्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः. There we have to cut. बभूवुर्भूषणानीव शुभाभूषणराजयः मृदुष्वङ्गेषु कासांश्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः. Correct. मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताशकासाञ्चित् मुखमारुतकम्पिताः अंशुकान्ताश्च कासांश्चिन्मुखमारुतकम्पिताः. Kasanchit only, kasounds is not there. No, sir. अंशुकान्ताश्च कासांश्चिन्मुखमारुत Kasanchit, not kasounds-chit. No, one extra sir you are giving. I am silly. I'm telling na, but I don't know. अंशुकान्ताश्च कासांश्चिन्मुखमारुतकम्पिताः. Yeah. So I was not talking about chins, no? After kasanchit. So there you were saying kasounds-chit. One after sa there was half sa there, but now second time you have. That is it. उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः अंशुकान्ताश्च कासांचिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेचिरे नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषा बबल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषा मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषिताम् मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषिता बबल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषा मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषिता.
बवल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषाम् मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषिताम् शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः वदन निःश्वासशिषेवे रावणं तदा तासावदन निःश्वासशिषेवे रावणं तदा शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः तासावदन निःश्वासशिषेवे रावणं तदा Pra will not be Dvitva, Kru will be a Dvitva, so not Kritya, Prakritya. Kru will have a pressure. But before that, Sa will have a Saprakritya. Pra will be normal. Saprakritya. So, what? Sapkritya is not there. So, Pra is not a Dvitva sound. Pra is normal. Kru and Sa are Dvitva sound. Saprakritya. Okay. शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः तासावदन निःश्वासशिषेवे रावणं तदा. Because Kru is not a conjunct. Rikara is Kru. But Tya is a conjunct. Ta and Ya. And Pra is a conjunct. Pa and Ra. So Sa is a Dvitva and Kru is a Dvitva. Pra is not a Dvitva over there. शर्करासवगन्धः स प्रकृत्यासुरभिः सुखः तासां वदन निःश्वासशिषेवे रावणं तदा रावणानन शङ्काश्च काश्चिद्रावणयोषितः रावणानन शङ्काश्च काश्चित् रावणयोषितः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः रावणानन शङ्काश्च काश्चित् रावणयोषितः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः रावणानन शङ्काश्च काश्चिद्रावणयोषितः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्य विभूषितान् बाहूनुपनिधायान्याः पारिहार्य विभूषितान् Short पारिहार्य विभूषितान् Correct. अंशुकानि च रम्याणि प्रमदास्तत्र शिष्यिरे शिष्यि. So ye sound has to come off here. शिष्यिरे. अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे बाहूनुपनिधायान्याः पारिहार्य विभूषितान्
अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे शिष्येरे, ye and not शिशिरे e. Correct. बाहूनुपनिधायान्याः पारिहार्य विभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिष्यिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अन्या वक्षसि चान्यस्यास्तस्याः काश्चित् पुनर्भुजम् अपरा त्वं मन्यस्यास्तस्याश्चाप्यपरा कुचौ अपरा त्वं मन्यस्यास्तस्याश्च sorry, अपरा त्वं कमन्यस्यास्तस्याश्चाप्यपरा कुचौ अपरा त्वं कमन्यस्यास्तस्याश्चाप्यपरा कुचौ अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वं कमन्यस्यास्तस्याश्चाप्यपरा कुचौ Thank you, Lalita ma. अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वं कमन्यस्यास्तस्याश्चाप्यपरा कुचौ निखिलाजी ऊरुपार्श्वकटी पृष्ठमन्योन्यस्य समाश्रिताः ऊरुपार्श्वकटी पृष्ठमन्योऽस्य समाश्रिताः पृष्ठम् अन्योन्यस्य ऊरुपार्श्वकटी पृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः ऊरुपार्श्वकटी पृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः ऊरुपार्श्वकटी पृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणासु मध्यमाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणा समुद्यमाः सुमध्यमाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणा सुमध्यमाः एकीकृतभुजा सर्वा सुषुपुस्तत्र योषितः एकीकृतभुजा सर्वा सुषुपुस्तत्र योषितः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणा सुमध्यमाः एकीकृतभुजा सर्वा सुषुपुस्तत्र योषितः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणासु मध्यमाः एकीकृतभुजा सर्वा सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे सुशुभे मत्तषट्पदा मालेव ग्रथिता सूत्रेषु शुभे मत्तषट्पदा अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रेषु शुभे मत्तषट्पदा अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे सुशुभे मत्तषट्पदा लतानां माधवे मासि फुल्लानां वायुसेवनात्
लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयम् अन्येन्यमालाग्रथितं संसक्तकुसुमोच्चयम् लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयम् लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयम् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनौ रावणस्य तत् आसीद्वनमिवोद्धूत धू रैट् वर्षाजी धू इवोद्धूतम् आसीद्वनमिवोद्धूतं स्त्रीवनौ रावणस्य तत् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनौ रावणस्य तत् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनौ रावणस्य तत् उच्चितेष्वपि सुव्यक्तं न तासां योषितान्तदा उच्चितेष्वपि सुव्यक्तम् उच्चितेष्वपि सुव्यक्तन्न तासां योषितान्तदा विवेकः शक्य आधातुं भूषणाङ्गाबरस्रजाम् विवेकः शक्य आधातुं भूषणाङ्गाम्बरस्रजाम् उचितेष्वपि सुव्यक्तन्नातासां योषितान्तदा विवेकः शक्य आधातुं भूषणाङ्गाम्बरस्रजाम् उचितेष्वपि सुव्यक्तं न तासां योषितान्तदा विवेकः शक्य आधातुं भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव ज्वलन्तः काञ्चनादीपः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव राजर्षिविप्रदैत्यानां गन्धर्वाणां च योषितः राजर्षिर्विप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसाञ्चाभवन् कन्यास्तस्य कामवशङ्गताः रक्षसाञ्चाभवन् कन्यास्तस्य कामवशङ्गताः राजर्षिर्विप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसाञ्चाभवन् कन्यास्तस्य कामवशङ्गताः राजर्षि विप्रवद so V is a dvitva राजर्षि विप्र because pra is a conjunct राजर्षि विप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसाञ्चाभवन् कन्यास्तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हताः स्त्रियः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः
समदामदनेनैव मोहिताः काश्चिदागताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः Good. युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदाः प्रसह्य न तत्र काश्चित् प्रमदाः प्रसह्य सह्य सर न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा न चान्यकामापि न चान्यपूर्वा विना वरार्हान् जनकात्मजान्तु विना वरार्हान् जनकात्मजान्तु न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हान् जनकात्मजान्तु Thank you, Nikhilji. न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हान् जनकात्मजान्तु गायत्री माँ न चाकुलीना न च हीनरूपा कुलीना न च हीनरूपा ना दक्षिणा नानुपचारयुक्ता दक्षिणानानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया विकान्तस्य न कामनीया न चाकुलीना न च हीनरूपा न दाक्षिणानानुपचारयुक्ता न दाक्षिणा ना दक्षिणा न चाकुलीना न च हीनरूपा न दक्षिणानानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया वेरी गुड न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य स्वबुद्धिस्तु हरीश्वरस्य यदीदृशी राघव धर्मपत्नी यदीदृशी राघव धर्मपत्नी So all the Mahaprana, Raghava, Dharma, Gha, Dha should come, huh? Ima Maharakshasa Raja Bharyaha महाराक्षस राजभार्याः Sujatamasyeति hi sadhu buddheः सुजातमस्येति हि साधु बुद्धेः हे देहे बभूव बुद्धस्तु हरीश्वर Istu. sorry Buddhi बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघव धर्मपत्नी इमा महाराक्षस राजभार्याः
सुजातमस्येति साधु बुद्धिः बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघव धर्मपत्नी इमा महाराक्षसराजभार्याः सुजातमस्येति साधु बुद्धेः पुनश्च सोचिन्तयदात्तरूपः नश्च सोचिन्तयदात्तरूपाः रूपः पुनश्च शोचिन्त्यदात्तरूपः यदात्त ध्रुवं विशिष्टा गुणतो हि सीता ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा यमस्य it's written as अथायमस्य here अथायमस्यां sorry I didn't hear it अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म लङ्केश्वरः कष्टमनार्यकर्म sorry मनार्यकर्म ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः सुन्दरकाण्डे नवमः सर्गः पुनश्च सोचिन्त्यदात्तरूपः ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः पुनश्च सोचिन्तयदात्तरूपः ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. With this grace, we have completed one more sarga. We dive into next immediately. Continue, Gatrima. तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम् दान्तकाञ्चन चित्राङ्गैर्वैदूर्यैश्च वरासनैः काञ्चन चित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हास्तरणोपेतैरुपपन्नं नोपेदैरुपपन्नं महाधनैः महाप्राणा should come, force should come. महाधनैः दान्तकाञ्चन चित्राङ्गैर्वैडूर्यैश्च वरासनैः Vaidu, no, not Vaidu. Vaidu, Alpa Prana.
वैदूर्यैश्चमरासनैः महार्हास्तरणोपेदैरुपपन्नं महाधनैः वेरी गुड दान्तकाञ्चन चित्राङ्गैर्वैदूर्यैश्च वरासनैः महार्हास्तरणोपेतैरुपपन्नं महाधनैः तस्य चैकतमे देशे दिव्यमालोपशोभितम् तस्य चैकतमे देशे दिव्यमालोपशोभितम् ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम् ददर्श पाण्डुरं छत्रं ताराधिपति सन्निभम् तस्य चैकतमे देशे दिव्यमालोपशोभितम् ददर्श पाण्डुरं छत्रं ताराधिपति सन्निभम् तस्य चैकतमे देशे दिव्यमालोपशोभितम् ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम् जातरूपपरिक्षिप्तं चित्रभानोः समप्रभम् जातरूपपरिक्षिप्तं चित्रभानो समप्रभम् प्रभम्भ महाप्राण समप्रभम् अशोकमाला विततं ददर्श परमासनम् अशोकमाला विदतं ददर्श परमासनं जातरूपपरिक्षिप्तं चित्रभानो समप्रभम् अशोकमाला विदतं ददर्श परमासनम् जातरूपपरिक्षिप्तं चित्रभानो समप्रभम् अशोकमाला विततं ददर्श परमासनम् वालव्यजनहस्ताभिर्वीज्यमानौ समन्ततः वालव्यजनहस्ताभिर्वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टौ वरधूपेन धूपितम् गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितम् वालव्यजनहस्ताभिर्वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वराधूपेन धूपितम् वरधूपेन not वरा वालव्यजनहस्ताभिर्वीज्यमानौ समन्ततः गन्धैश्च विविधैर्जुष्टौ वरधूपेन धूपितम् परमास्तरणास्तीर्णमाविकाजिन संवृतम् परमास्तरणास्तीर्णम् आविकाजित संवृतम् नकार दामभिर्वरमाल्यानां समन्तादुपशोभितम् कामबीर्वरमाल्यानां समन्तदुपशोभितम् परमास्तरणास्तीर्णम् आविकाजितन जिन sorry आविकाजिन not जित okay आविकाजिन संवृतम् दामबीर्वरमाल्यानां समन्तदुपशोभितम् दामभिर्वर not भीर भिर short and महाप्राण okay परमास्तरणास्तीर्णमाविकाजिन संवृतम् दामभिर्वरमाल्यानां समन्तादुपशोभितम् तस्मिन् जीमुतसङ्काशं प्रदीप्तोज्ज्वलकुण्डलम्
तस्मिञ्जीमूत सङ्काशं प्रदीप्तोज्ज्वलकुण्डलम् Good. लोहिताक्षं महाबाहुं महारजतवाससम् लोहिताक्षं महाबाहुं महारजतवाससम् Sorry, ma'am. No. Somebody is there. Hello? Yes, we are hearing you. You have to chant that verse number 7. Yeah. Sandhyar Tasmin Jeemuta Sankasha. जीमूत सङ्काशं प्रदीप्तोज्ज्वलकुण्डलं लोकिताक्षं महाबाहुं महारजतवाससम् Thank you, Gayatri. Thank you, sorry. Tasmin Pradiptojjwalakundalam Lohitaksham Mahabahum Maharajatavasasam. Lalita Rajwadeji. Next 10 verses. Lohitenanuliptangam chandanena sugandhina. लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदंसतडिद्गुणम् सन्ध्यारक्तमिवाकाशे तोयदं सतदिग्गुणम् लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतदिग्गुणम् सतडिद्गुणम् Correct. लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदंसतडिद्गुणम् वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम् सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम् वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम् Surupam, Ru is Dirgha, Kamarupinam, that Ru is also Dirgha Rukara. Vritamabharanair divyai Surupam Kamarupinam Savrukshavana Gulmadhyam Prasuptamiva Mandaram Kriditvo Paratau Ratrau Varabharana Bhushitam क्रीडित्वोपरतौ रात्रौ वराभरणभूषितम् Kriditvo, D will have a pressure, so then that tune will fit. क्रीडित्वोपरतौ रात्रौ वराभरणभूषितम् यं राक्षसकन्यानां राक्षसानां सुखावहम् प्रियं राक्षसानां सुखावहम् क्रीडित्वोपरतौ रात्रौ वराभरणभूषितम् प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् क्रीडित्वोपरतौ रात्रौ वराभरणभूषितम् प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः पीत्वाप्युपरतं चापि ददर्श स महाकपिः आस्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् नीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागौ रावणं वानरोत्तमः निःश्वसन्तं यथा नागौ रावणं वानरोत्तमः
आसाद्य परमोद्विग्नः सोपासर्पत्सु भीतवत् आसाद्य परमोद्विग्नः सोपासर्पत्सु भीतवत् निश्वसन्तं यथा नागौ रावणं वानरोत्तमः आसाद्य परमोद्विग्नः सुभीतवत् Sarpata you said, that's why that tune went. okay, So okay. आसाद्य परमोद्विग्नः सोपासर्पत्सु भीतवत् correct. निश्वसन्तं यथा नागौ रावणौ वानरोत्तमः आसाद्य परमोद्विग्नः सोपासर्पत्सु भीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबौ राक्षसशार्दूलं प्रेक्षते स्म महाकपिः क्षीबौ राक्षसशार्दूलं प्रेक्षते स्म महाकपिः अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबौ राक्षसशार्दूलं प्रेक्षते स्म महाकपिः अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबौ राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनौ शुभम् शुशुभे राक्षसेन्द्रस्य स्वपतः शयनौ शुभम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् शुशुभे राक्षसेन्द्रस्य स्वपतः शयनौ शुभम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् Good. शुशुभे राक्षसेन्द्रस्य स्वपतः शयनौ शुभम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ काञ्चनाङ्गदसन्नद्धौ ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावत विषाणाग्रैरापीडनकृतव्रणौ ऐरावत विषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनां सौ विष्णुचक्रपरीक्षितौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ ऐरावत विषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ चक्र च द्वित्वा परीक्षितौ रीद्वित्वा ओके ऐरावत विषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनां सौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातां सौ सङ्गतौ बलसंयुतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ Yes, thank you, Lalita ma. पीनौ समसुजातां सौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीयकलक्षितौ. Nikhila ji put in Daily Gita 5 minutes more. Indra ji, today you are not volunteering. I'm taking you for next 3 verses. We'll do 18, 19 and 20 with you. I think because last time you were fumbling, so you are not volunteering today, but 3 verses you try.
संहतौ परिघाकारौ वृत्तौ करिकरोपमौ संहतौ परिघाकारौ वृतौ करिकरोपमौ वृत्तौ डबल त Ma'am? वृत्तौ वृत्तौ डबल वृ- त वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विभोरगौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरघौ संहत गौ घौ नो गौ अल्प गौ प्राण गौ गौ Okay. संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ वेरी गुड संहतौ परिघाकारौ वृत्तौ परिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विभोरगौ क्षतजकल्पेन सुशीतेन सुगन्धिना सशक्त जग क्षत सशक्त सशक्त क्षत सशक्षत जगल्पेन शुषितेन सुगन्धिना धिना महाप्राण चन्दनेन परार्घ्येन स्वनुलिप्तौ स्वलङ्कृतौ चन्दनेन पराधेन घेन नो परार्घ्येन घ पराध्येन धेन घेन घ क ख घ okay, I'm having then okay pararkhena swanuliptau I'll do it again. swanuliptau No. चन्दनेन परार्घ्येन स्वनुलिप्तौ स्वलङ्कृतौ चन्दनेन परार्घेन स्वनुलिप्तौ स्वलङ्कृतौ शशक्षत जकल्पेन शुषितेन सुगन्धिना चन्दनेन पराध्येन परार्घेन स्वनुलिप्तौ स्वलङ्कृतौ सुशीतेन have to maintain dirghavade not sushitena sushitena शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्घ्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिसेवितौ यक्षपन्नगगन्धर्वदेवदानववराविणौ यक्षपन्नगन्धर्व देवदानवराविणौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिसेवितौ यक्षपन्नगन्धर्व देवदान वराविणौ Good. Thank you, Indiraji. Good. You should volunteer Thank you very much. 2-3 verses at least so that you will get your confidence. You are doing good. Thanks. उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वदेवदानवराविणौ. We pause over here and continue next week. Complete the chapter, go into next. Let's pause for today so that the daily Gita can start. You have a Varshaji? doubt, Nikhilaji? Yes, Varshaji. 19th verse. Chandanena pararthena. I also have dha there, not gha. It is gha, pararghena. Okay, thank you. But if anything is different, I'll verify.
Okay, but I don't think so. It is parargam. Okay, let us close the session and run for daily Gita. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Sita Ramachandrarpanamastu. Hari Om everyone. Thank you for joining. Let's meet next Tuesday to conclude this Saturday. Hari Om. Hari Om. Hari Om. Thank you very much, Varshaji. Thank you. My pleasure. Thank you.